शिव गुरु महामंत्र जीवन में एक बार भी सुन लिया तो पुत्र हो या पुत्री हमेशा सुरक्षित रहेगा, क्योंकि भगवान शिव से ही योग, धर्म, कर्म, वैदिक ज्ञान का उद्गम हुआ है भक्तों। इसलिए जो भी भक्त भगवान शिव को गुरु मानकर पूजते हैं उन्हें शिव जी की कृपा तुरंत प्राप्त होता है, क्योंकि इस ब्रह्मांड के निर्माता भगवान शिव के ही हाथों से व्यक्ति का जन्म और मृत्यु का निर्धारण होता है भक्तों। आज मैं भगवान शिव का एक ऐसा मंत्र उच्चारण पाठ करने जा रहा हूं जिसको सच्ची श्रद्धा से श्रवण करके कोई भी व्यक्ति अपनी और अपने पुत्र या पुत्री को हमेशा सुरक्षित रखने का वरदान भगवान शिव जी से प्राप्त कर सकते हैं। मान्यता है कि जो भी व्यक्ति भगवान शिव को गुरु मानकर इस मंत्र का नित्य दिन या सिर्फ सोमवार के दिन एक माला जाप करते हैं या नियम अनुसार मंत्र संख्या के तहत पूरा 108 बार मंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से श्रवण करते समय खुद की रक्षा और अपने सभी संतानों की रक्षा करने की प्रार्थना करते हुए भगवान शिव का ध्यान करते हैं, उनकी प्रार्थना सफल होती है भक्तों। भगवान शिव जी की कृपा से सभी मनोकामनाओं की पूर्ति बहुत ही तीव्र गति से होता है, क्योंकि ये बहुत ही प्रभावशाली और लाभकारी मंत्र है। भगवान शिव अपने भक्तों को कभी नाराज नहीं करते हैं। सच्ची श्रद्धा से मंत्र उच्चारण पाठ को पूरा 108 बार सुने। आपकी और आपके पुत्र पुत्रियों की रक्षा भगवान शिव हमेशा करेंगे भक्तों। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन।
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्चाधास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयं शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूतपिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन
गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन गृहभूत पिशाचाश्च धास्त्रैलोक्ये विचरन्ति ये दुराद आसु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् शिवो गुरुः शिवो देवः शिवो बन्धुः शरीरिणां शिव आत्मा शिवो जवः शिवादन यत्र किञ्चन। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान पर भरोसा रखें। भगवान शिव आपकी और आपके संतानों की रक्षा सदैव करेंगे भक्तों।